रक्ताक्षं कृष्णवर्णं च द्विभुजं मोहनाकृतिं खड्गं दण्डम् अभयकरहस्तं करुप्पण्णस्वामी नमोऽस्तुते। कृष्णवर्णाय खड्गहस्ताय अश्ववाहनाय सर्वालङ्कारभूषिताय करुप्पण्णस्वामी नमो नमः। तस्य रूपं ध्यायामि अनुवर्तते रुद्रं स्वसङ्गमे भूतानां सेनायां यदिष्ठति चन्दनेन अलङ्कृतं मधुरं गन्धं निर्गच्छति भूतात्मनां त्र्यन्तकः चन्दनभीष्टेन आनन्दयति महाखड्गं प्रयुज्य शीघ्रम् आगच्छन्तु करुप्पण्णस्वामी नमो नमः। रक्ताक्षं कृष्णवर्णं च द्विभुजं मोहनाकृतिं खड्गं दण्डम् अभयकरहस्तं करुप्पण्णस्वामी नमोऽस्तुते। कृष्णवर्णाय खड्गहस्ताय अश्ववाहनाय सर्वालङ्कारभूषिताय करुप्पण्णस्वामी नमो नमः। तस्य रूपं ध्यायामि अनुवर्तते रुद्रं स्वसङ्गमे भूतानां सेनायां यदिष्ठति चन्दनेन अलङ्कृतं मधुरं गन्धं निर्गच्छति भूतात्मनां त्र्यन्तकः चन्दनभीष्टेन आनन्दयति महाखड्गं प्रयुज्य शीघ्रम् आगच्छन्तु करुप्पण्णस्वामी नमो नमः। रक्ताक्षं कृष्णवर्णं च द्विभुजं मोहनाकृतिं खड्गं दण्डम् अभयकरहस्तं करुप्पण्णस्वामी नमोऽस्तुते। कृष्णवर्णाय खड्गहस्ताय अश्ववाहनाय सर्वालङ्कारभूषिताय करुप्पण्णस्वामी नमो नमः। तस्य रूपं ध्यायामि अनुवर्तते रुद्रं स्वसङ्गमे भूतानां सेनायां यदिष्ठति चन्दनेन अलङ्कृतं मधुरं गन्धं निर्गच्छति भूतात्मनां त्र्यन्तकः चन्दनभीष्टेन आनन्दयति महाखड्गं प्रयुज्य शीघ्रम् आगच्छन्तु करुप्पण्णस्वामी नमो नमः। रक्ताक्षं कृष्णवर्णं च द्विभुजं मोहनाकृतिं खड्गं दण्डम् अभयकरहस्तं करुप्पण्णस्वामी नमोऽस्तुते। कृष्णवर्णाय खड्गहस्ताय अश्ववाहनाय सर्वालङ्कारभूषिताय करुप्पण्णस्वामी नमो नमः। तस्य रूपं ध्यायामि अनुवर्तते रुद्रं स्वसङ्गमे भूतानां सेनायां यदिष्ठति चन्दनेन अलङ्कृतं मधुरं गन्धं निर्गच्छति भूतात्मनां त्र्यन्तकः चन्दनभीष्टेन आनन्दयति महाखड्गं प्रयुज्य शीघ्रम् आगच्छन्तु करुप्पण्णस्वामी नमो नमः। रक्ताक्षं कृष्णवर्णं च द्विभुजं मोहनाकृतिं खड्गम् अभयकरहस्तं करुप्पण्णस्वामी नमोऽस्तुते। कृष्णवर्णाय खड्गहस्ताय अश्ववाहनाय सर्वालङ्कारभूषिताय करुप्पण्णस्वामी नमो नमः। तस्य रूपं ध्यायामि अनुवर्तते रुद्रं स्वसङ्गमे भूतानां सेनायां यदिष्ठति चन्दनेन अलङ्कृतं मधुरं गन्धं निर्गच्छति भूतात्मनां त्र्यन्तकः चन्दनभीष्टेन आनन्दयति महाखड्गं प्रयुज्य शीघ्रम् आगच्छन्तु करुप्पण्णस्वामी नमो नमः। रक्ताक्षं कृष्णवर्णं च द्विभुजं मोहनाकृतिं खड्गं दण्डम् अभयकरहस्तं करुप्पण्णस्वामी नमोऽस्तुते। कृष्णवर्णाय खड्गहस्ताय अश्ववाहनाय सर्वालङ्कारभूषिताय करुप्पण्णस्वामी नमो नमः। तस्य रूपं ध्यायामि अनुवर्तते रुद्रं स्वसङ्गमे भूतानां सेनायां यदिष्ठति चन्दनेन अलङ्कृतं मधुरं गन्धं निर्गच्छति भूतात्मनां त्र्यन्तकः चन्दनभीष्टेन आनन्दयति महाखड्गं प्रयुज्य शीघ्रम् आगच्छन्तु करुप्पण्णस्वामी नमो नमः। करुप्पण्णस्वामी नमो नमः। करुप्पण्णस्वामी नमो नमः।